इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुनीत त्रिपाठी। आदौ मुख्यवार्ताः। भारतस्य नागपट्टिनं श्रीलङ्कयोः काङ्केशन्तुरै इत्यस्य मध्ये 40 वर्षानन्तरं पुनरेकदा नौकायानसेवा समारब्धा। अमेरिकी विदेशमन्त्री एंटनी ब्लिंकनः कतर देशस्य प्रधानमन्त्रिणा सह मेलनं कृतवान्। उक्तवान् च यत् इजराइल देशस्य कार्याचरणं कस्यापि प्रतिक्रियायाम् अपि नास्ति, अपितु आत्मरक्षायाम्। अजय अभियानस्य अन्तर्गतम् इजराइल देशतः 35 अधिकाः भारतीयाः अद्य प्रातः भारतं प्रत्यावर्तिताः। आईसीसी इति पुरुषाणां क्रिकेट विश्वचषक प्रतिस्पर्धायाम् अहमदाबादस्य नरेन्द्र मोदी क्रीडाङ्गणे पाकिस्तानदलेन भारतदलाय 92 धावनाङ्काः सम्मुखी स्थापिताः। अथ वार्ताः विस्तरेण। अद्य भारतस्य नागपट्टिनं तः प्रस्थिता प्रथमं नौकायानं श्रीलङ्कायाः जाफना क्षेत्रे काङ्केशन्तुरै इति जलपोतस्थानके सम्प्राप्तम्। भारत श्रीलङ्कयोः मध्ये प्रचलिता एषा नौकासेवा प्रायशः सार्धहोरासु 6 सामुद्रिक मील इति दूरितां सम्पूरयति। भारतीय नौवहन निगमन लिमिटेड द्वारा संचालितायाः द्रुतगति नौकासेवायाः यात्रिक्षमता 150 अस्ति। प्रधानमंत्री नरेन्द्र मोदी उक्तवान् यत् भारतं श्रीलङ्का च राजनयिक आर्थिक सम्बन्धेषु एतस्य नूतनस्य अध्यायस्य प्रारम्भं कुर्वन्ति। श्री मोदी अद्य दृश्यश्रव्य आभाषीय सन्देशमाध्यमेन भारतस्य नागपट्टिनम् अथ श्रीलङ्कायाः काङ्केशन्तुरै मध्ये नौकासेवायाः शुभारम्भं सम्बोधयन् आसीत्। श्री मोदी समुदीरितवान् यत् नागपट्टिनं काङ्केशन्तुरै चेत्येतयोः मध्ये नौकासेवायाः शुभारम्भं सम्बन्धान् सुदृढीकरणाय एकं महत्वपूर्णं कीर्तिमत् अस्ति, यतोहि द्वयोः देशद्वयस्य संस्कृतेः सघनं ऐतिह्यं सहभागित्वं करोति। अस्मिन् अवसरे श्री मोदी संसूचितवान् यत् नागपट्टिनम् अस्य समीपवर्ती क्षेत्राणि श्रीलङ्का समेत्य नैकैः देशैः सह सामुद्रिक व्यापाराय प्रसिद्धानि सन्ति। अथ पूमपुहार जलपोतस्थानकस्य उल्लेखं तु प्राचीन तमिल साहित्ये एकं व्यापारिक केन्द्रं रूपेण सम्प्राप्यते। जलपोतस्थानक जलमार्ग मन्त्री आयुष मंत्री च सर्वानंद सोनोवालः तमिलनाडोः नागपट्टिनम् अथ श्रीलङ्कायाः काङ्केशन्तुरै चेत्येतयोः मध्ये नौकासेवां हरितध्वजं प्रदर्शितवान्। विदेशमन्त्री डॉक्टर एस जयशंकरोऽपि अस्मिन् कार्यक्रमे आभासीय माध्यमेन सम्मिलितः जातः, यत्र 40 वर्षानन्तरम् अस्याः नौकासेवायाः पुनर्स्थापना अभवत्। शान्ते समुद्रे एषा नौकासेवा 3 होरासु काङ्केशन्तुरै जलपोतस्थानके सम्प्राप्स्यति। कार्यक्रमे एकेन दृश्यश्रव्य आभाषीय सन्देशमाध्यमेन श्रीलङ्कायाः राष्ट्रपतिः रानिल विक्रमसिंघेः नौकासेवानां पुनर्स्थापनायां स्वराष्ट्रस्य सहायतायै भारतस्य अस्य उपक्रमस्य प्रशंसां विहितवान्। एंटनी ब्लिंकन इत्यनेन उक्तं यत् इजराइल देशस्य प्रत्युत्तरं प्रतिक्रियायां न भूत्वा आत्मरक्षायाम् अस्ति। ह्यः कतर देशस्य प्रधानमन्त्रिणा साकम् एकस्मिन् संयुक्त वार्ताहराणां सम्मेलने तेनोक्तं यत् हमास इत्यनेन भीषण आततायी प्रहारेण 1300 यावत् जनाः मारिताः। अतएव इजराइल देशं गजायाम् एतादृशस्य अभियानस्य प्रयोजनं जातम्। श्री ब्लिंकनेन उक्तं यत् गजायां मानवीय सहयोग प्रेषणं कष्टपूर्णं वर्तते। कारणम् अस्ति यत् आततायी समूहः हमासः अधुनापि सामान्य नागरिकान् कवच सदृशं प्रयोगं करोति। फिलिस्तीनी नागरिकान् दक्षिणी गजा गन्तुम् अवरोधयति। तेनोक्तं यत् अमेरिकीय
कतर साकं स्वमित्रैः सह मिलित्वा मानवीय सहयोगं प्रेषयितुं प्रयासरतः वर्तते। श्री ब्लिंकन महोदयेनोक्तं यत् निर्दोषान् हानिः न स्यात् इति, अतः एव संभवं सतर्कता आवश्यकी। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair इत्यत्र अथ न्यूज़ ऑन AIR चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। इजराइल देशात् भारतस्य अजय अभियानस्य अन्तर्गतं 35,200 भारतीयाः अद्य प्रातः नवदिल्लीं प्रत्यावर्तिताः। अजय अभियानस्य अन्तर्गतं इजराइल देशाय भारतेन अद्य द्वितीयवारम् उड्डयनं भरितम्। डॉक्टर राजकुमार रंजन सिंहः इंदिरा गांधी अन्ताराष्ट्रिय विमानस्थानके यात्रिणां स्वागतम् अकरोत्। लोकसभाध्यक्षः ओम बिड़ला अद्य P20 इत्यस्य अध्यक्षतां ब्राजील देशाय समर्पितवान्। दिल्ल्याः यशो भूमौ नवमस्य P20 अध्यक्षतायाः सफल समापनानन्तरं श्री बिड़ला ब्राजीलस्य चैम्बर ऑफ डेप्यूटीज इत्यस्य अध्यक्षाय श्री आर्थर सीजर पेरेरा डी लीरा इत्यस्मै अध्यक्षता समर्पिता। समापन समारोहं प्रवदन् लोकसभाध्यक्षः अकथयत् यत् गौरववहाः विषयाः वर्तन्ते यत् सर्वैः सांसदैः P20 सम्मेलनावधौ संयुक्त वक्तव्यम् आत्मसात् कृतम्। अत्रावसरे श्री ओम बिड़लाः तुर्की देशस्य बृहत्तम राष्ट्रिय सभायाः अध्यक्षेण रूसस्य च फेडरल असेम्बली काउंसिल अध्यक्षेण वेलेंटीना मतविनेका इत्यनया सह वार्तां कृतवान्। जम्मूकश्मीरे यत्र सर्वैः जनाः मन्दिरेषु श्वः आरभ्य प्रचल्यमानानां नवदिवसीय नवरात्रि उत्सवानां सज्जतायां संलग्नाः सन्ति, तत्रैव श्री माता वैष्णो देवी श्राइन बोर्ड इत्यनेन जम्मू विमानपत्तनस्थानकात् मन्दिरं समीपे पंक्षी इत्यत्र उदग्र विमानस्थानकं यावत् प्रत्यक्ष उदग्र विमानसेवा विचार्यते। केंद्रीय मंत्री जितेन्द्र सिंहः सामाजिक अंतर्जाल संदेशे कथितवान् यत् नवरात्रावधौ तीर्थयात्रिभिः उदग्र विमान सेवा मेलिष्यति। सम्प्रति शुल्कं न निर्धारितं, परञ्च एकस्मै भ्रमणाय 5,000 रूप्यकाणि निर्धारितानि भवेत् इति आशा अस्ति। यात्रिणः स्वीयारक्षणम् अन्तर्जालपटले उत वा प्रत्यक्षरूपेण कर्तुं शक्नुवन्ति। जम्मू संभागस्य वार्ताहरः संसूचितवान् यत् उत्सवोऽयं 15 दिनाङ्कात् समारप्स्यते। प्रधानमन्त्री नरेन्द्र मोदी अद्य मुम्बय्याम् अन्ताराष्ट्रिय ओलम्पिक समित्याः 1,40,अधिकैकशतमस्य सत्रस्य उद्घाटनं करिष्यति। उद्घाटन समारोहे अन्ताराष्ट्रिय ओलम्पिक समित्याः अध्यक्षः थॉमस वाकः, अन्ये सदस्याः, प्रख्याताः क्रीडकाः, भारतीय ओलम्पिक संघं समेत्य विभिन्न क्रीडा संघानां प्रतिनिधयः सम्मिलिताः भविष्यन्ति। वाणिज्य उद्योग मंत्रिणा पीयूष गोयलेन प्रधानमंत्री गतिशक्ति योजनायाः 2 वर्षोपरान्ते ह्यः नवदिल्ल्यां प्रधानमंत्री गतिशक्ति इत्यस्याः योजनायाः एकः सारांशः प्रख्यापितः। सारांशेऽस्मिन् अष्टानुवर्ति उपयोगस्य विषयाः सम्मिलिताः सन्ति, ये सम्पूर्णदेशे प्रधानमंत्री गतिशक्ति योजनायाः समग्राणां लाभानां प्रदर्शयन्ति। पंजाब राज्ये राज्यारक्षिबलेन केन्द्रीय विभागैः सह एकस्मिन् संयुक्त अभियाने बृहत्तमा सफलता अधिगता। ध्येयं वर्तते यत् एतेन बलेन लश्करे तैयबा इत्यस्य आतंकि समूहस्य जनद्वयं निगडितम्। ICC इति पुरुषाणां क्रिकेट विश्वचषक प्रतिस्पर्धायाम् अहमदाबादस्य नरेन्द्र मोदी क्रीडाङ्गणे पाकिस्तान दलेन भारतस्य समक्षे 92,100 धावनाङ्कानां लक्ष्यं समर्पितम् इति वार्ताः।